शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परः शतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते। नमस्तस्यै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेव मनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम्। ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। येष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो
भगवान् देवकी सुतः अमृतांशोद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकी नन्दनः सृष्टेति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः शङ्खभृन्नन्दकी चक्रीति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामा सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनः काल इति दिग्बन्धनः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे पारायणे विनियोगः ध्यानम् क्षीरोधन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां माला क्लुप्तासनस्थः स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदाशङ्खपाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशा शिरोद्वौर्मुखमपि दहनो यस्य वास्तेयमप्तिः अन्तःस्थं यस्य विश्वं सुरनरखगोभोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौसेयवासं श्रीवत्साकं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षः स्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदस्याम मायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः
भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्तानुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्टः स्थविरो ध्रुवः अग्राह्यः शाश्वतो कृष्णो लोहिताक्षः प्रतर्धनः प्रभूतस्त्रीककुब्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेताः प्रजाभवः अह संवत्सरो व्याळः प्रत्यह सर्वदर्शनः अज सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोग विनिष्कृतः वसुर्वसुमनः सत्यः समात्मा समितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा भभ्रू विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यग्नो वेदाग्नो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्ज गदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् न मेयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विस्तृतात्मा सुरारिः गुरुर्गुरुर्तमो धामा सत्य
अमात्यः सत्यपराक्रमः निमिषो निमिषः स्रग्वी वाचस्पतिरुदारधीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः सिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भानुः ससबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मः पराक्रमः भूतभव्य भवन्नादः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपानिधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर् आदिदेवः पुरन्दरः अशोकस्तारणस्तारः सूरः सौरिर्जनेश्वरः अनुकूलः सतावर्तः पद्मे पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवान् मितासनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्दिः परमस्पष्टः तुष्टः पुष्टः सुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः
ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्धोऽनर्धो महाकोशो महाभोगो महाधनः अनिर्विणः स्तविष्टो भूधर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृत्तपः सोमः पुरजित् पुरसत्तमः विनयो जयः सत्यसन्धो दासार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधि सयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदिस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिवः स्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामगः साम निर्वाणं भेषजं भिषक् संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदः श्रीसः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकत्रयाश्रयः स्वक्षः स्वङ्गः सतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा
सत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतश्चक्षुर नीसः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोधा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनैकस्तवः कः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाज्ञो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो घृतासीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृतासोऽमृतवपुः
सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोदम्बरो स्वत्था चानुरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वाः सप्तेदाः सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतः स्वास्यः प्राग्वंसो वंशवर्धनः भारभृत्कथितो योगी योगी सः सर्वकामदः आश्रमः श्रवणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मः परायणः अभिप्रायः प्रियार्होरः प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विणः सदामर्षि लोकधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्तिः स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्योर्जितशासनः शब्दातिगः शब्दसहः शिशिरः सर्वरीकरः अक्रूरः पेसलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुविरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सप्तधाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्य मन्नमन्नादयेव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खबृन्नन्दकी चक्री सार्ज्ञधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्री सर्वप्रहरणायुध ॐ नमः इति वनमाली गदी सार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु
वनमाली गदी सार्ङ्गी शङ्खे चक्रे च नन्दके श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदी सार्ङ्गी शङ्खे चक्रे च नन्दके श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतो नम इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनः समुद्रः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्धमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान् यः सधोत्ताय शुचिस्तद्गतिमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूप गुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतिथिरत्यासु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवः परायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानामशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्ति श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्वौ चन्द्रार्कनक्षत्रा खं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वसे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञान
तत्सर्वमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीं लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नमः इति। अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभ सुरोत्तमा भक्तानामनुरक्तानां त्राता भव जनार्दना। श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डवः सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ॐ नमः इति। व्यास उवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयं सर्वभूतानि वासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु त ॐ नमः इति। पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। श्रीराम नाम वरानन ॐ नमः इति। ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। श्रीसहस्रकोटियुगधारिणे नमः ॐ नमः इति। सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। श्रीभगवानुवाच अन्यन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्ताः विषण्णाः शिथिलाश्च भीताः
घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेः स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीवसिष्ठ उवाच भगवन्केन विधिना नामभिर्वेङ्कटेश्वरं पूजयामास तं देवं ब्रह्मा तु कमलैश्शुभैः। पृच्छामि तानि नामानि गुणयोगपराणि किं मुख्यवृत्तीनि किं ब्रूहि लक्षकाण्यथवा हरेः। नारद उवाच नामान्यनन्तानि हरेः गुणयोगानि कानिचित् मुख्यवृत्तीनि चान्यानि लक्षकाण्यपराणि च। परमार्थैः सर्वशब्दैरेको ज्ञेयः पुरः पुमान् आदिमध्यान्तरहितस्तव्यक्तोऽनन्तरूपभृत् चन्द्रार्कवह्निया व्याद्याग्रहर्क्षाणि नभो दिशः अन्वयव्यतिरेकाभ्यां सन्ति नो सन्ति यन्मतेः। तस्य देवस्य नाम्नां हि पारं गन्तुं हि कः क्षमः। तथापि चाभिधानानि वेङ्कटेशस्य कानिचित् ब्रह्मगीतानि पुण्यानि तानि वक्ष्यामि सुव्रत। यदुच्चारणमात्रेण विमुक्ताघः परं व्रजेत् वेङ्कटेशस्य नाम्नां हि सहस्रस्य ऋषिर्विधिः। छन्दोऽनुष्टुप्तधा देवः श्रीवत्साङ्को रमापतिः बीजभूतस्तथोङ्कारो ह्रीं क्लीं शक्तिश्च कीलकम्। ॐ नमो वेङ्कटेशायेत्यादिर्मन्त्रोऽत्र कथ्यते। ब्रह्माण्डगर्भः कवचमस्त्रं चक्रगदाधरः विनियोगोऽभीष्टसिद्धौ हृदयं सामगायनः। अस्य श्रीवेङ्कटेशसहस्रनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीवत्साङ्को रमापतिर्देवता। ॐ बीजं ह्रीं शक्तिः क्लीं कीलकं ब्रह्माण्डगर्भ इति कवचम् चक्रगदाधर इत्यस्त्रं सामगानमिति हृदयम्। ॐ नमो वेङ्कटेशायेत्यादिर्मन्त्रः श्रीवेङ्कटेशप्रीत्यर्थे जपे विनियोगः। ध्यानम् भास्वच्चन्द्रमसौ यदीयनयने भार्या यदीया रमा यस्माद्विश्वसृडप्यभूद्यमिकुलं यद्ध्यानयुक्तं सदा। नाथो यो जगतां नगेन्द्रदुहितुर्नाथोऽपि यद्भक्तिमान् तातो यो मदनस्य यो दुरितः तं वेङ्कटेशं भजे। ऊर्ध्वौ हस्तौ यदीयौ सुररिपुदळने बिभ्रतौ शङ्खचक्रे सेव्यावङ्घ्रि स्वकीयावभिदधदधरो दक्षिणो यस्य पाणिः तावन्मात्रं भवाब्धिं गमयति भजतामूरुगो वामपाणिः। श्रीवत्साङ्कश्च लक्ष्मीर्यदुरसि लसतस्तं भजे वेङ्कटेशम् इति ध्यायन् वेङ्कटेशं श्रीवत्साङ्कं रमापतिं। वेङ्कटेशो विरूपाक्ष इत्यारभ्य जपेत् क्रमात्। ॐ वेङ्कटेशो विरूपाक्षो विश्वेशो विश्वभावनः विश्वसृड्विश्वसंहर्ता विश्वप्राणो विराड्वपुः शेषाद्रिनिलयो शेषभक्तदुःखप्रणाशनः शेषस्तुत्यः शेषशायी विशेषज्ञो विभुस्वभूः विष्णुर्जिष्णुश्च वर्धिष्णुरुत्सहिष्णुः सहिष्णुकः भ्राजिष्णुश्च ग्रहिष्णुश्च वर्तिष्णुश्च भरिष्णुकः
कालयन्ता कालगोप्ता कालः कालान्तकोऽखिलः कालगम्यः कालकण्ठ्यवन्द्यः कालकलेश्वरः शम्भुः स्वयंभूरम्भोजनाभिस्तम्भितवारिधिः अम्भोधिनन्दिनी जानिशोणाम्भोजपदप्रभः कम्बुग्रीवः शम्बरारिरूपः शम्बरजेक्षणः बिम्बाधरो बिम्बरूपी प्रतिबिम्बक्रियातिगः गुणवान् गुणगम्यश्च गुणातीतो गुणप्रियः दुर्गुणध्वंसकृत् सर्वसुगुणो गुणभासकः परेशः परमात्मा च परं ज्योतिः परागतिः परं पदं वियद्वासः पारम्पर्यशुभप्रदः ब्रह्माण्डगर्भो ब्रह्मण्यो ब्रह्मस्पृड्ब्रह्मबोधितः ब्रह्मस्तुत्यो ब्रह्मवादी ब्रह्मचर्यपरायणः सत्यव्रतार्थसन्तुष्टः सत्यरूपी झषाङ्गवान् सोमकप्राणहारी च नीताम्नायोऽब्धिसञ्चरः देवासुरवरस्तुत्यः पतन्मन्दरधारकः धन्वन्तरिः कच्छपाङ्गः पयोनिधिविमन्धकः अमरामृतसन्धाता धृतसम्मोहिनी वपुः हरिमोहकमायावी रक्षः सन्दोहभञ्जनः हिरण्याक्षविदारी च यज्ञो यज्ञविभावनः यज्ञेयोर्विसमुद्धर्ता लीलाक्रोडः प्रतापवान् दण्डकासुरविध्वंसी वक्रदंष्ट्रः क्षमाधरः गन्धर्वशापहरणः पुण्यगन्धो विचक्षणः करालवक्त्रः सोमार्कनेत्रः षड्गुणवैभवः श्वेतघोणीघूर्णितभ्रूर्घुर्घुरध्वनिविभ्रमः दाघ्रीया नीलकेशी च जाग्रदम्बुजलोचनः घृणावान् घृणिसम्मोहो महाकालाग्निदीधितिः ज्वालाकराळवदनो महोल्लाकुलवीक्षणः सटानिर्भिन्नमेघौघो दंष्ट्रारुग्व्याप्तदिक्तटः उच्छ्वासाकृष्टभूतेशो निःश्वासत्यक्तविश्वसृट् अन्तर्भ्रमज्जगद्गर्भोऽनन्तो ब्रह्मकपालहृत् उग्रो वीरो महाविष्णुर्ज्वलनः सर्वतोमुखः नृसिंहो भीषणो भद्रो मृत्युः सनातनः सभास्तम्भोद्भवो भीमः शिरोमाली महेश्वरः द्वादशादित्यचूडालः कल्पधूमसटाच्छविः हिरण्यकोरस्थलभिन्नखः सिंहमुखोन्नगः प्रह्लादवरदो धीमान् भक्तसङ्घप्रतिष्ठितः ब्रह्मरुद्रादिसंसेव्यः सिद्धसाध्यप्रपूजितः लक्ष्मीनृसिंहो देवेशो ज्वालाजिह्वान्त्रमालिकः खड्गी खेटी महेश्वासी कपाली मुसलीहली पाशीशूली महाबाहुर्ज्वरघ्नो रोगलुण्ठकः मौञ्जीयुक्छात्रकोदण्डी कृष्णाजिनधरो वटुः अधीतवेदो वेदान्तोद्धारको ब्रह्मनैष्ठिकः अहीनशयनप्रीतः आदितेयो नघो हरिः संवित्प्रियः सामवेद्यो बलिवेश्मप्रतिष्ठितः बलिक्षालितपादाब्जो विन्ध्यावलिविमानितः त्रिपादभूमिस्वीकर्ता विश्वरूपप्रदर्शकः धृतत्रिविक्रमस्वाङ्घ्रिनखभिन्नाण्डखर्परः पज्जातवाहिनीधारा पवित्रितजगत्प्रयः विधिसम्मानितः पुण्यो दैत्ययोद्धा जयोर्जितः सुरराज्यप्रदः शुक्रमदहृत्सुगतीश्वरः जामदग्न्यः कुठारी च कार्तवीर्यविदारणः रेणुकाया शिरोहारी दुष्टक्षत्रियमर्दनः वर्चस्वी दानशीलश्च धनुष्मान् ब्रह्मवित्तमः अत्युदग्रः समग्रश्च न्यग्रोधो दुष्टनिग्रहः रविवंशसमुद्भूतो राघवो भरताग्रजः कौसल्यातनयो रामो विश्वामित्रप्रियङ्करः ताटकारिः सुबाहुघ्नो बलातिबलमन्त्रवान् अहल्याशापविच्छेदी प्रविष्टजनकालयः स्वयंवरसभासंस्थ ईशचापप्रभञ्जनः जानकीपरिणेता च जनकाधीशसंस्तुतः जमदग्नितनूजातयोद्धा योध्यादिपाग्रणीः पितृवाक्यप्रतिपालस्त्यक्तराज्यः स लक्ष्मणः
ससीतश्चित्रकूटस्थो भरताहितराज्यकः काकदर्पप्रहर्ता च दण्डकारण्यवासकः पञ्चवट्यां विहारी च स्वधर्मपरिपोषकः विराधः अगस्त्य मुख्यमुनिसम्मानितः पुमान् इन्द्रचापधरः खड्गधरश्चाक्षयसायकः खरान्तको दूषणारिस्त्रिशिरस्करिपुर्वृषशः ततः शूर्पणखानासाच्छेता वल्कलधारकः जटावान् पर्णशालास्थो मारीचबलमर्दकः पक्षिराट्कृतसंवादो रवितेजा महाबलः शबर्यानीतफलभुक् हनूमत्परितोषितः सुग्रीवाभयदो दैत्यकायक्षेपणभासुरः सप्ततालसमुच्छेत्ता वालिहृत्कपिसंवृतः वायुसूनुकृता सेवस्त्यक्तपम्पः कुशासनः उदन्वत्तीरगशूरो विभीषणवरप्रदः सेतुकृद्वैत्यः प्राप्तलङ्कोऽलङ्कारवान् स्वयम् अतिकायशिरच्छेत्ता कुम्भकर्णविभेदनः दशकण्ठशिरोध्वंसी जाम्बवत्प्रमुखावृतः जानकीशः सुराध्यक्षः साकेतेशः पुरातनः पुण्यश्लोको वेदवेद्यः स्वामितीर्थनिवासकः लक्ष्मीसरक्केलिलोलो लक्ष्मीशो लोकरक्षकः देवकी गर्भसम्भूतो यशोदेक्षणलालितः वसुदेवकृतस्तोत्रो नन्दगोपमनोहरः चतुर्भुजः कोमलाङ्गो गदावान्नीलकुन्तलः पूतना प्राणसंहर्ता तृणावर्तविनाशनः गर्गारोपितनामाङ्को वासुदेवो ह्यधोक्षजः गोपिकास्तन्यपायी च बलभद्रानुजोच्युतः वैयाघ्रनखभूषश्च वत्सजिद्वत्सवर्धनः क्षीरसाराशनरतो दधिभाण्डप्रमर्दनः नवनीतापहर्ता च नीलनीरदभासुरः आभीरदृष्टदौर्जन्यो नीलपद्मनिभाननः मातृदर्शितविश्वास्य उलूखलनिबन्धनः नलकूबरशापान्तो गोधूलिच्छुरिताङ्गकः गोसङ्घरक्षकः श्रीशो बृन्दारण्यनिवासकः वत्सान्तको बकद्वेषी दैत्याम्बुदमहानिलः महाजगरचण्डाग्निश्चकटप्राणकण्टकः इन्द्रसेव्यः पुण्यगात्रः करजिच्छण्डदीधितिः तालपक्वफलाशी च काळीयफणिदर्पः नागपत्नीस्तुतिप्रीतः प्रलम्बासुरखण्डनः दावाग्निबलसंहारी फलाहारी गदाग्रजः गोपाङ्गनाचेलचोरः पाधोलीलाविशारदः वंशगानप्रवीणश्च गोपीहस्ताम्बुजार्चितः मुनिपत्न्याहृताहारो मुनिश्रेष्ठो मुनिप्रियः गोवर्धनाद्रिसन्धर्ता सङ्क्रन्दनतमोपहः सदुद्यानविलासी च रासक्रीडापरायणः वरुणाभ्यर्चितो गोपी प्रार्थितः पुरुषोत्तमः अक्रूरस्तुतिसम्प्रीतः कुब्जा यौवनदायकः मुष्टिकोरः प्रहारी च चाणूरोदरधारणः मल्लयुद्धाग्रगण्यश्च पितृबन्धनमोचकः मत्तमातङ्गपञ्चास्यः कंशग्रीवानिकृन्तनः उग्रसेनप्रतिष्ठाता रत्नसिंहासनस्थितः कालनेमिखलद्वेषी मुचुकुन्दवरप्रदः साल्वसेवितदुर्धर्ष राजस्मयनिवारणः रुक्मिगर्वापहारी च रुक्मिणीनयनोत्सवः प्रद्युम्नजनकः कामी प्रद्युम्नो द्वारकाधिपः मण्याहर्ता महामायो जाम्बवत्कृतसङ्गरः जाम्बूनदाम्बरधरो गम्यो जाम्बवती विभुः कालिन्दी प्रथिता रामकेलिर्गुञ्जावतंसकः मन्दारसुमनोभास्वान् शचाशाभीष्टदायकः सत्राजिन्मानसोल्लासी सत्याजानिश्चुभावहः शतधन्वहरसिद्धः पाण्डवप्रियकोत्सवः भद्रप्रियः सुभद्राया भ्राता नाग्नाजिती विभुः किरीटकुण्डलधरः कल्पपल्लवलालितः भैष्मीप्रणयभाषावान् मित्रविन्दाधिपो भयः
स्वमूर्तिकेलिसम्प्रीतो लक्ष्मणोदारमानसः प्राज्योतिषाधिपध्वंसी तत्सैन्यान्तकरो मृतः भूमिस्तुतो भूरिभोगो भूषणाम्बरसंयुतः बहुरामाकृताह्लादो गन्धमाल्यानुलेपनः नारदादृष्टचरितो देवेशो विश्वराड्गुरुः बाणबाहुविदारश्च तापज्वरविनाशकः उषोद्धर्षयिता व्यक्तः शिववाक्तुष्टमानसः महेशज्वरसंस्तुत्य शीतज्वरभयान्तकः मृगराजोद्धारकश्च प्रौण्ड्रकादिवधोद्यतः विविधारिच्छलोद्विग्नब्राह्मणेषु दयापरः जरासन्धबलद्वेषि केशिदैत्यभयङ्करः चक्री चैद्यान्तकः सभ्यो राजबन्धविमोचकः राजसूयः विर्भोक्ता स्निग्धाङ्गः शुभलक्षणः धानाभक्षणसम्प्रीतः कुचेलाभीष्टदायकः सत्त्वादिगुणगम्भीरो द्रौपदीमानरक्षकः भीष्मध्येयो भक्तवश्यो भीमपूज्यो दयानिधिः दन्तवक्त्रशिरच्छेत्ता कृष्णः कृष्णासखः स्वराट् वैजयन्ती प्रमोदी च बर्हि बर्हविभूषणः पार्थकौरवसन्धानकारी दुःशासनान्तकः बुद्धो विशुद्धः सर्वज्ञः क्रतुहिंसाविनिन्दकः त्रिपुरस्त्रीमानभङ्गः सर्वशास्त्रविशारदः निर्विकारो निर्ममश्च निराभासो निरामयः जगन्मोहकधर्मी च दिग्वस्त्रो दिक्पतीश्वरः कल्कीम्लेच्छ प्रहर्ता च दुष्टनिग्रहकारकः धर्मप्रतिष्ठाकारी च चातुर्वर्ण्यविभागकृत् युगान्तको युगाक्रान्तो युगकृद्युगभासकः कामारिः कामकारी च निष्कामः कामितार्थदः भर्गो वरेण्यः सवितुश्चान्गी वैकुण्ठमन्दिरः हयग्रीवः कैटभारिः ग्राहज्ञो गजरक्षकः सर्वसंशयविच्छेत्ता सर्वभक्तसमुत्सुकः कपर्दी कामहारी च कलाकाष्ठा स्मृतिर्धृतिः अनादिरप्रमेयौजः प्रधानः सन्निरूपकः निर्लेपो निःस्पृहो सङ्गो निर्भयो नीतिपारगः निष्प्रेष्यो निष्क्रियश्शान्तो निष्प्रपञ्चो निधिर्नयः कर्म्यकर्मी विकर्मी च कर्म्येप्सुः कर्मभावनः कर्माङ्गः कर्मविन्यासो महाकर्मी महाव्रती कर्मभुक् कर्मफलदः कर्मेशः कर्मनिग्रहः नरो नारायणो दान्तः कपिलः कामदः शुचिः तप्ता जप्ता क्षमालावान् गन्ता नेता लयो गतिः शिष्टो द्रष्टा रिपुद्वेष्टा रोष्टा वेष्टा महानटः रोद्धा बोद्धा महायोद्धा श्रद्धावान् सत्यधीशुभः मन्त्री मन्त्रो मन्त्रगम्यो मन्त्रकृत्परमन्त्रहृत् मन्त्रभृन्मन्त्रफलदो मन्त्रेशो मन्त्रविग्रहः मन्त्राङ्गो मन्त्रविन्यासो महामन्त्रो महाक्रमः स्थिरधीस्थिरविज्ञानस्थिरप्रज्ञस्थिरासनः स्थिरयोगस्थिराधारस्थिरमार्गस्थिरागमः निःश्रेयसो निरीहोऽग्निर्निरवद्यो निरञ्जनः निर्वैरो निरहङ्कारो निर्बन्धो निरसूयकः अनन्तोऽनन्तबाहुरुरनन्ताङ्घ्रिरनन्तधृक् अनन्तवक्त्रोऽनन्ताङ्गोऽनन्तरूपो ह्यनन्तकृत् ऊर्ध्वरेता ऊर्ध्वलिङ्गो ह्यूर्ध्वमूर्ध्वध्वशाखकः ऊर्ध्वा ऊर्ध्वाध्वरक्षी च ह्यूर्ध्वज्वालो निराकुलः बीजं बीजप्रदो नित्यो निदानं निष्कृतिः कृती महानणीयन् गरिमा सुषमा चित्रमालिकः नभस्पृञ्जभसो ज्योतिर्नभस्वान्निर्नभानभः अभुर्विभुः प्रभुः शम्भुर्महीयान् भूर्भुवाकृतिः महानन्दो महाशूरो महोराश्मिर्महोत्सवः महाक्रोधो महाज्वालो महाशान्तो महागुणः सत्यव्रतः सत्यपरः सत्यसन्धः सताङ्गतिः सत्येशः सत्यसङ्कल्पः सत्यचारित्रलक्षणः अन्तश्चरो ह्यन्तरात्मा परमात्मा चिदात्मकः रोचनो रोचमानश्च साक्षी सौरिर्जनार्दनः
मुकुन्दो नन्दनिष्पन्दस्वर्णबिन्दुः पुरन्दरः अरिन्दमस्सु मन्दश्च कुन्दमन्दारहासवान् स्यन्दनारूढचन्दाङ्गो ह्यानन्दी नन्दनन्दनः अनसूयानन्दनोत्रिनेत्रानन्दः सुनन्दवान् शङ्खवान् पङ्कजकरः कुङ्कुमाङ्को जयाङ्कुशः अम्भोजमकरन्दाढ्यो निष्पङ्को गरुपङ्किलः इन्द्रश्चन्द्ररथश्चन्दो त्रिचन्द्रश्चन्द्रभासकः उपेन्द्र इन्द्रराजश्च वागीन्द्रश्चन्द्रलोचनः प्रत्यक्पराक्परं धाम परमार्थः परात्परः अपारवाक्पारगामी पारावारः परावरः सहस्वानर्थदाता च सहनः साहसी जयी तेजस्वी वायुविशिखी तपस्वी तापसोत्तमः ऐश्वर्योद्भूतिकृद्भूतिरैश्वर्याङ्गकलापवान् अम्भोधिशायी भगवान् सर्वज्ञः सामपारगः महायोगी महाधीरो महाभोगी महाप्रभुः महावीरो महातुष्टिर्महापुष्टिर्महागुणः महादेवो महाबाहुर्महाधर्मो महेश्वरः समीपगो दूरगामी स्वर्गमार्गनिरर्गलः नगो नगधरो नागो नागेशो नागपालकः हिरण्मयस्वर्णरेता हिरण्यार्चिर्हिरण्यदः गुणगण्यश्चरण्यश्च पुण्यकीर्तिः पुराणगः जन्मभृज्जन्यसन्नद्धो दिव्यपञ्चायुधो वशी दौर्जन्यभङ्गः पर्जन्यः सौजन्यनिलयोनिलः जलान्धरान्तको भस्मदैत्यनाशी महामनाः श्रेष्ठश्रविष्ठो द्राघिष्ठो गरिष्ठो गरुडध्वजः ज्येष्ठो द्रढिष्ठो वर्षिष्ठो द्राघीयान् प्रणवः फणी सम्प्रदायकरस्वामी सुरेशो माधवो मधुः निर्निमेषो विधिर्वेद बलवान् जीवनं बली स्मर्ता श्रोता विकर्ता च ध्याता नेता समो समः होता पोता महावक्ता रन्ता मन्ता खलान्तकः दाता ग्राहयिता माता नियन्तानन्त वैभवः गोप्ता गोपयिता हन्ता धर्मजागरिता धवः कर्ता क्षेत्रकरक्षेत्रप्रद क्षेत्रज्ञ आत्मवित् क्षेत्री क्षेत्रहर क्षेत्रप्रिय क्षेमकरो मरुत् भक्तिप्रदो मुक्तिदायी शक्तिदो युक्तिदायकः शक्तियुग्मौक्तिकस्रग्वी सूक्तिराम्नाय सूक्तिगः धनञ्जयो धनाध्यक्षो धनिको धनदाधिपः महाधनो महामानी दुर्योधनविमानितः रत्नाकरो रत्नरोची रत्नगर्भाश्रयः शुचिः रत्नसानुनिधिर्मौळिरत्नभारत्नकङ्कणः अन्तर्लक्ष्योऽन्तरभ्यासी चान्तर्ध्येयोजितासनः अन्तरङ्गो दयावांश्च हृन्तर्मायो महार्णवः सरससिद्धरसिकः सिद्धिः साध्यः सदा गतिः आयुःप्रदो महायुष्मानर्चिष्मानोषधीपतिः अष्टश्रीरष्टभागोष्टककुव्याप्तयशोव्रती अष्टापदः सुवर्णाभो ह्यष्टमूर्तिस्त्रिमूर्तिमान् अस्वप्नस्वप्नगस्वप्नः सुस्वप्नफलदायकः दुःस्वप्नध्वंसको ध्वस्तदुर्निमित्तः शिवङ्करः सुवर्णवर्णः सम्भाव्यो वर्णितो वर्णसम्मुखः सुवर्णमुखरीतिरशिवध्यातपदाम्बुजः दाक्षायणीवचस्तुष्टो दूर्वासो दृष्टिगोचरः अम्बरीशव्रतप्रीतो महाकृत्तिविभञ्जनः महाभिचारकध्वंसी कालसर्पभयान्तकः सुदर्शनः कालमेघश्यामः श्रीमन्त्रभावितः हेमाम्बुजः सरस्सायी श्रीमनोभाविताकृतिः श्रीपदत्ताम्बुजस्रग्वी श्रीकेळी श्रीनिधिर्भवः श्रीप्रदो वामनो लक्ष्मीनायकश्च चतुर्भुजः सन्तृप्तस्तर्पितस्तीर्थस्नातृसौख्यप्रदर्शकः अगस्त्यस्तुतिसंहृष्टो दर्शिताव्यक्तभावनः कपिलार्चिः कपिलवान् सुस्नाताघविपाटनः वृषा कपिः कपिस्वामी मनोऽन्तस्थितविग्रहः वह्निप्रियोऽर्थसम्भाव्यो जनलोकविधायकः
वह्निप्रभो वह्नितेज शुभाभीष्टप्रदो यमी वारुणक्षेत्रनिलयो वरुणो वारणार्चितः वायुस्थानकृतावासो वायुगो वायुसंभृतः यमान्तकोऽभिजननो यमलोकनिवारणः यमिनामग्रगण्यश्च संयमीयमभावितः इन्द्रोद्यानसमीपस्थ इन्द्रदृग्विषयप्रभुः यक्षराट्सरसीवासो यक्षयन्निधिकोशकृत् स्वामितीर्थकृतावासः स्वामिध्येयो ह्यधोक्षजः वराहाद्यष्टतीर्थाभिसेविताङ्घ्रिसरोरुहः पाण्डुतीर्थाभिषिक्ताङ्गो युधिष्ठिरवरप्रदः भीमान्तःकरणारूढः श्वेतवाहनसख्यमान् नकुलाभयदो माद्री सह देवाभिवन्दितः कृष्णाशपथसन्धाता कुन्तीस्तुतिरतोदमी नारदादिमुनिस्तुत्यो नित्यकर्मपरायणः दर्शिताव्यक्तरूपश्च वीणानादप्रमोदितः षट्कोटितीर्थचर्यावान् देवतीर्थकृताश्रमः बिल्वामलजलस्नायी सर्वस्वत्यम्बुसेवितः तुम्बुरूदकसंस्पर्श जनचित्ततमोपहः मत्स्यवामनकूर्मादितीर्थराजः पुराणभृत् चक्रध्येयपदाम्भोजः शङ्खपूजितपादुकः रामतीर्थविहारी च बलभद्रप्रतिष्ठितः जामदग्न्यसरस्तीर्थजलसेचनतर्पितः पापापहारिकीलालसुस्नाताघविनाशनः नभो गङ्गाभिषिक्तश्च नागतीर्थाभिषेकवान् कुमारधारातीर्थस्थो वटुवेषः सुमेखलः वृद्धस्य सुकुमारत्वप्रदः सौन्दर्यवान् सुखी प्रियं वदो महाकुक्षिर्विक्ष्वाकुकुलनन्दनः नीरगोक्षीरधाराभूर्वराहाचलनायकः भरद्वाजप्रतिष्ठावान् बृहस्पतिविभावितः अञ्जनाकृतपूजावान् आञ्जनेयकरार्चितः अञ्जनाद्रिनिवासश्च मुञ्जकेशः पुरन्दरः किन्नरद्वयसम्बन्धि बन्धमोक्षप्रदायकः वैखानसमखारम्भो वृषज्ञेयो वृषाचलः वृषकायप्रभेत्ता च क्रीडनाचारसम्भ्रमः सौवर्चलेयविन्यस्तराज्यो नारायणः प्रियः दुर्मेधो भञ्जकप्राज्ञो ब्रह्मोत्सवमहोत्सुकः भद्रासुरशिरश्छेत्र भद्रक्षेत्री सुभद्रवान् मृगयाक्षीर्णसन्नाहः शङ्कराजन्यतुष्टिदः स्थाणुस्थो वैनतेयाङ्गभावितो ह्यशरीरवान् भोगीन्द्रभोगसंस्थानो ब्रह्मादिगणसेवितः सहस्रार्कश्छटाभास्वद्विमानान्तस्थितो गुणी विश्वक्सेनकृतस्तोत्रः सनन्दनपरिवृतः जाह्नव्यादिनदीसेव्यः सुरेश्यादभिवन्दितः सुराङ्गनानृत्यपरो गन्धर्वोद्गायनप्रियः राकेन्द्रुसङ्काशनखः कोमलाङ्घ्रिसरोरुहः कच्छपप्रपदः कन्दगुल्फकः स्वच्छकूर्परः मेदुरस्वर्णवस्त्राढ्यकटिदेशस्थमेखलः प्रोल्लसच्छुरिकाभास्वत्कटिदेशः शुभङ्करः अनन्तपद्मजस्थाननाभिर्मौक्तिकमालिकः मन्दारचाम्पेयमाली रत्नाभरणसंभृतः लम्बयज्ञोपवीते च चन्द्रश्रीखण्डलेपवान् वरदोभयदश्चक्री शङ्खी कौस्तुभदीप्तिमान् श्रीवत्साङ्कितवक्षस्को लक्ष्मीसंश्रितहृत्तटः नीलोत्पलनिभाकारश्चोणाम्भोजसमाननः कोटिमन्मथलावण्यश्चन्द्रिकास्मितपूरितः सुधास्वच्छोर्ध्वपुण्ड्रश्च कस्तूरीतिलकाञ्चितः पुण्डरीकेक्षणस्वच्छो मौलिशोभाविराजितः पद्मस्थः पद्मनाभश्च सोममण्डलगोबुधः वह्निमण्डलगः सूर्यः सूर्यमण्डलसंस्थितः श्रीपतिर्भूमिजानिश्च विमलाद्यभिसंवृतः जगत्कुटुम्बजनिता रक्षकः कामितप्रदः अवस्थात्रययन्ता च विश्वतेजत्स्वरूपवान् ज्ञप्तिर्ज्ञेयो ज्ञानगम्यो ज्ञानातीतः सुरातिगः
ब्रह्माण्डान्तर्बहिर्व्याप्तो वेङ्कटाद्रिगदाधरः वेङ्कटाद्रिगदाधर ॐ नमः इति। एवं श्रीवेङ्कटेशस्य कीर्तितं परमाद्भुतम् नाम्नां सहस्रं संश्राव्यं पवित्रं पुण्यवर्धनम् श्रवणात् सर्वदोषघ्नं रोगघ्नं मृत्युनाशनं दारिद्र्यभेदनं धर्म्यं सर्वैश्वर्यफलप्रदम् कालाहि विषविच्छेदिज्वरापस्मारभञ्जनम् विद्याभिलाषी विद्यावान् धनार्थी धनवान् भवेत् अनन्तकल्पजीवी स्यादायुष्कामो महायशः पुत्रार्थी सुगुणान् पुत्रान् लभेतायुष्मतस्ततः सङ्ग्रामे शत्रुविजयी सभायां प्रतिवादिजित् दिव्यैर्नामभिरेभिस्तु तुलसीपूजनात् सकृत् वैकुण्ठवासी भगवत्सदृशो विष्णुसन्निधौ कल्हारपूजनान् मासाद्वितीयैव यक्षराट् नीलोत्पलार्चनात् सर्वराजपूज्यः सदा भवेत् हृत्संस्थितैर्नामभिस्तु भूयादृग्विषयो हरिः वाञ्छितार्थं तदा दत्त्वा वैकुण्ठं च प्रयच्छति त्रिसन्ध्यां यो जपे नित्यं सम्पूज्य विधिना विभुम् त्रिवारं पञ्चवारं वा प्रत्यहं क्रमशो यमी मासादलक्ष्मीनाशः स्याद्विमासात् स्यान्नरेन्द्रता त्रिमासान् महदैश्वर्यं ततः सम्भाषणं भवेत् मासं पठन्यूनकर्मपूर्तिं च समवाप्नुयात् मार्गभ्रष्टश्च सन्मार्गं गतः स्वस्वं स्वकीयकम् चाञ्चल्यचित्तो चाञ्चल्यं मनस्वास्थ्यं च गच्छति आयुरारोग्यमैश्वर्यं ज्ञानं मोक्षं च विन्दति सर्वान् कामान् अवाप्नोति शाश्वतं च पदं तथा सत्यं सत्यं पुनः सत्यं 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 न संशयः इति श्रीब्रह्माण्डपुराणे वसिष्ठनारदसंवादे श्रीवेङ्कटाचलमाहात्म्ये श्रीवेङ्कटेशसहस्रनामस्तोत्रं सम्पूर्णम्। अस्य श्रीहनुमत्सहस्रनामस्तोत्रमहामन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप्-छन्दः श्रीहनुमान् महारुद्रो देवता ह्रीं श्रीं ह्रौं ह्रां बीजं श्रीं इति शक्तिः किलिकिलबुबुकारेण इति कीलकम् लङ्काविध्वंसनेति कवचम् मम सर्वोपद्रवशान्त्यर्थे मम सर्वकार्यसिद्ध्यर्थे जपे विनियोगः ध्यानम् प्रतप्तस्वर्णवर्णाभं संरक्तारुणलोचनं सुग्रीवादियुतं ध्यायेत् पीताम्बरसमावृतं गोष्पदीकृतवाराशिं पुच्छमस्तकमीश्वरम् ज्ञानमुद्रां च बिभ्राणं सर्वालङ्कारभूषितं वामहस्तसमाकृष्टदशास्याननमण्डलम् उद्यद्दक्षिणदोर्दण्डं हनूमन्तं विचिन्तयेत् हनूमान् श्रीप्रदो वायुपुत्रो रुद्रो नयोजरः अमृत्युर्वीरवीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुणाकारो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशनः शिवः शर्वः परो व्यक्तो व्यक्ताव्यक्तो धराधरः पिङ्गकेशः पिङ्गरोमाश्रितिगम्यः सनातनः अनादिर्भगवान् दिव्यो विश्वहेतुर्नराश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्तः कल्याणप्रकृतीश्वरः विश्वम्भरो विश्वमूर्तिर्विश्वाकारोऽध विश्वपः
विश्वात्मा विश्वसेव्योऽध विश्वो विश्वधरो रविः विश्वचेष्टो विश्वगम्यो विश्वध्येयः कलाधरः प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो वेद्यो वनेचरः बालो वृद्धो युवा तत्त्वं तत्त्वगम्यः सखाह्यजः अञ्जनासूनुरव्यग्रो ग्रामस्यान्तो धराधरः भूर्भुवस्वर्महर्लोको जनो लोकस्तपोव्ययः सत्यमोङ्कारगम्यश्च प्रणवो व्यापकोमलः शिवधर्मः प्रतिष्ठाता रामेष्टः फल्गुणप्रियः गोष्पदीकृतवारीशः पूर्णकामोधरापतिः रक्षोघः पुण्डरीकाक्षः शरणागतवत्सलः जानकी प्राणदाता च रक्षः प्राणापहारकः पूर्णः सत्यः पीतवासा दिवाकरसमप्रभः द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः अक्षघ्नो रामदूतश्च शाकिनी जीविताहरः बुभुकारहतारातिर्गर्वपर्वतमर्दनः हेतुस्त्वहेतुः प्रांशुश्च विश्वकर्ता जगद्गुरुः जगन्नाथो जगन्नेता जगदीशो जनेश्वरः जगत्श्रितो हरिश्रीशो गरुडस्मयभञ्जकः पार्थध्वजो वायुपुत्रः सितपुच्छोऽमितप्रभः ब्रह्मपुच्छः परब्रह्मपुच्छो रामेष्टकारकः सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरञ्जीवी प्रसन्नश्च सदाशिवः सन्मतिः सद्गतिर्भुक्तिमुक्तिदः कीर्तिदायकः कीर्तिः कीर्तिप्रदश्चैव समुद्रः श्रीप्रदः शिवः उदधिक्रमणो देवः संसारभयनाशनः वालिबन्धनकृद्विश्वजेता विश्वप्रतिष्ठितः लङ्कारिः कालपुरुषो लङ्केशगृहभञ्जनः भूतावासो वासुदेवो वसुस्त्रिभुवनेश्वरः श्रीरामरूपः कृष्णस्तु लङ्काप्रासादभञ्जनः कृष्णः कृष्णस्तुतः शान्तः शान्तिदो विश्वभावनः विश्वभोक्ताधमारघ्नो ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगोलाङ्गुलीमालीलाङ्गूलाहतराक्षसः समीरतनुजो वीरो वीरमारो जयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशोमितरो माधरामभक्तविधायकः ध्याता ध्येयो जगत्साक्षी चेता चैतन्यविग्रहः ज्ञानदः प्राणो जगत्प्राणः समीरणः विभीषणप्रियः शूरः पिप्पलाश्रयसिद्धिदः सिद्धः सिद्धाश्रयः कालः कालभक्षकपूजितः लङ्केशनिधनस्थायी लङ्कादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रश्च कालाग्निः प्रलयान्तकः कपिलः कपिशः पुण्यरातिर्द्वादशराशिगः सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मणप्राणदाता च सीता जीवनहेतुकः रामध्यायी हृषीकेशो विष्णुभक्तो जटीबली देवारिदर्पः होता धाता कर्ता जगत्प्रभुः नगरग्रामपालस्य शुद्धो बुद्धो निरन्तरः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमांश्च दुराराध्यस्तपः साध्यो महेश्वरः जानकी घनशोकोत्थतापहर्ता पराशरः वाङ्मयः सदसद्रूपः कारणं प्रकृते परः भाग्यदो निर्मलो नेता पुच्छलङ्काविदाहकः पुच्छबद्धो यातु धानो यातु धानरिपुप्रियः छायापहारी भूतेशो लोकेशः सद्गतिप्रदः प्लवङ्गमेश्वरः क्रोधः क्रोधसंरक्तलोचनः क्रोधहर्ता तापहर्ता भक्ता भयवरप्रदः भक्तानुकम्पी विश्वेशः पुरुहूतः पुरन्दरः अग्निर्विभावसुर्भास्वान्यमो निर्वृतिरेव च वरुणो वायुगतिमान् वायुः कुबेर ईश्वरः रविश्चन्द्रः कुजः सौम्यो गुरुः काव्यश्चनेश्वरः
राहुः केतुर्मरुद्दाता धाता हर्ता समीरजः मशकीकृतदेवारिर्दैत्यारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथीपदाम्भोजस्येतुबन्धविशारदः स्वाहा स्वधाः विःकव्यं हव्यवाहः प्रकाशकः स्वप्रकाशो महावीरो मधुरोमितविक्रमः उड्डीनोड्डीनगतिमान् सद्गतिः पुरुषोत्तमः जगदात्मा जगद्योनिर्जगदन्तो ह्यनन्तरः विपाप्मा निष्कलं क्रोध महान् महदहङ्कृतिः खं वायुः पृथिवी चापो वह्निर्दिक्कालये कलः क्षेत्रज्ञः क्षेत्रपालश्च पल्वलीकृतसागरः हिरण्मयः पुराणश्च खेचरो भूचरो मनुः हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्य उद्गीधो वेदाङ्गो वेदपारगः प्रतिग्रामस्थितः सद्यः स्फूर्तिदाता गुणाकरः नक्षत्रमाली भूतात्मा सुरभिः कल्पपादपः चिन्तामणिर्गुणनिधिः प्रजाद्वारमनुत्तमः पुण्यश्लोकः पुरारातिः मतिमान् शर्वरीपतिः किल्किलारावसन्त्रस्तभूतप्रेतपिशाचकः ऋणत्रयहरः सूक्ष्मस्थूलः सर्वगतिः पुमान् अपस्मारहरः स्मर्ता श्रुतिर्गाधा स्मृतिर्मनुः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं यतीश्वरः नादरूपं परं ब्रह्म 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 पुरातनः एकोनेको जनः शुक्लः स्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसस्तमः तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कायो बृहद्यशाः बृहद्धनुर्बृहत्पादो बृहन्मूर्धा बृहत्स्वनः बृहत्कर्णो बृहन्नासो बृहद्बाहुर्बृहत्तनुः बृहद्गलो बृहत्कायो बृहत्पुच्छो बृहत्करः बृहद्गतिर्बृहत्सेवो बृहल्लोकफलप्रदः बृहद्भक्तिर्बृहद्वाञ्छा फलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचलसंश्रयः उत्तराशास्थितः श्रीशो दिव्यौषधिवशः खगः शाखामृगः कपीन्द्रोऽध पुराणः प्राणचञ्चुरः चतुरो ब्राह्मणो योगी योगिगम्यः परोवरः अनादिनिधनो व्यासो वैकुण्ठः पृथिवीपतिः अपराजितो जितारातिः सदानन्ददयीशिता गोपालो गोपतिर्योद्धा कलिस्फालः परात्परः मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाताध तत्त्वज्ञस्तत्त्वं तत्त्वप्रकाशकः शुद्धो बुद्धो नित्ययुक्तो भक्ताकारो जगद्रथः प्रलयोमितमायश्च मायातीतो विमत्सरः मायानिर्जितरक्षाश्च मायानिर्मितविष्टपः मायाश्रयश्च निर्लेपो मायानिर्वर्तकः सुखी सुखं सुखप्रदो नागो महेशकृतसंस्तवः महेश्वरः सत्यसन्धः शरभः कलिपावनः रसो रसज्ञः सन्मानो रूपं चक्षुश्रुतिरवः घ्राणं गन्धस्पर्शनं च स्पर्शो हिङ्कारमानगः नेति नेतीति गम्यश्च वैकुण्ठभजनप्रियः गिरिशो गिरिजाकान्तो दुर्वासः कविरङ्गिराः भृगुर्वसिष्ठश्च वनो नारदस्तुम्बुरुर्हरः विश्वक्षेत्रं विश्वबीजं विश्वनेत्रं च विश्वपः याजको याजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धिक्षमा तन्द्रा मन्त्रो मन्त्रयितासुरः राजेन्द्रो भूपतिरूढो माली संसारसारथिः नित्यः सम्पूर्णकामश्च भक्तकामधुगुत्तमः गणपः केशवो भ्राता पिता माता धमारुतिः सहस्रमूर्धा सहस्रास्य सहस्राक्षः सहस्रपात्
कामजित्कामदहनः कामः काम्यफलप्रदः मुद्रोपहारी रक्षोघ्नः क्षितिभारहरो बलः नखदंष्ट्रायुधो विष्णुभक्तो भक्ताभयप्रदः दर्पः दर्पदो दंष्ट्रा शतमूर्तिरमूर्तिमान् महानिधिर्महाभागो महाभर्गो महर्धिदः महाकारो महायोगी महातेजा महाद्युतिः महाकर्मा महानादो महामन्त्रो महामतिः महाशमो महोदारो महादेवात्मको विभुः रुद्रकर्मा क्रूरकर्मा रत्ननाभः कृतागमः अम्भोधिलङ्घनः सिद्धः सत्यधर्मा प्रमोदनः जितामित्रो जयः सोमो विजयो वायुवाहनः जीवो धाता सहस्रांशुर्मुकुन्दो भूरि दक्षिणः सिद्धार्थः सिद्धिदः सिद्धः सङ्कल्पः सिद्धिहेतुकः सप्तपातालचरणः सप्तर्षिगणवन्दितः सप्ताब्धिलङ्घनो वीरः सप्तद्वीपोरुमण्डलः सप्ताङ्गराज्यसुखदः सप्तमातृनिषेवितः सप्तलोकैकमकुटः सप्तहोत्रस्वराश्रयः सप्तसामोपगीतश्च सप्तपातालसंश्रयः सप्तच्छन्दोनिधिः सप्तच्छन्द सप्तजनाश्रयः मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः पराभिचारशमनो दुःखः बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नवनाथमहेश्वरः मेखलीकवची खड्गी भ्राजिष्णुर्जिष्णुसारथिः बहुयोजनविस्तीर्णपुच्छः पुच्छहतासुरः दुष्टहन्ता नियमिता पिशाचग्रहशातनः बालग्रहविनाशी च धर्मनेता कृपाकरः उग्रकृत्यश्चोग्रवेग उग्रनेत्रः शतक्रतुः शतमन्युस्तुतः स्तुत्यस्तुतिस्तोता महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशनः रक्षोऽग्निदावो ब्रह्मेश श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारणः मेघजीवनहेतुश्च मेघश्यामः परात्मकः समीरतनयो धाता तत्त्वविद्याविशारदः अमोघो मोघवृष्टिश्चाभीष्टदोनिष्टनाशनः अर्धोऽनर्धापहारी च समर्थो रामसेवकः अर्धिधन्यो सुरारातिः पुण्डरीकाक्ष आत्मभूः सङ्कर्षणो विशुद्धात्मा विद्याराशिः सुरेश्वरः अचलोद्धारको नित्यस्येतु कृद्रामसारथिः आनन्दः परमानन्दो मत्स्यः कूर्मो निधिश्चयः वराहो नारसिंहश्च वामनो जमदग्निजः रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरिः नन्दी भृङ्गी च चण्डी च गणेशो गणसेवितः कर्माध्यक्षः सुरारामो विश्रामो जगतीपतिः जगन्नाथः कपीशश्च सर्वावासः सदाश्रयः सुग्रीवादिस्तुतो दान्तः सर्वकर्माप्लवङ्गमः नखदारितरक्षश्च नखयुद्धविशारदः कुशलः सुधनः शेषो वासुकिस्तक्षकस्तथा स्वर्णवर्णो बलाढ्यश्च पुरुजेताघनाशनः कैवल्यदीपः कैवल्यो गरुडो पन्नगो गुरुः क्लीक्लीरावहतारातिगर्वः पर्वतभेदनः वज्राङ्गो वज्रवक्त्रश्च भक्तवज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तपनो भक्ततापनिवारकः शरणं जीवनं भोक्ता नानाचेष्टोधचञ्चलः स्वस्थस्त्वस्त्वास्त्यः दुःखश्चातनः पवनात्मजः पवनः पावनः कान्तो भक्ताङ्गः सहनो बलः मेघनादरिपुर्मेघनादसंहृतराक्षसः क्षरोक्षरो विनीतात्मा वानरेशः सताङ्गतिः श्रीकण्ठश्चितिकण्ठश्च सहायः सहनायकः
अस्थूलस्वननुर्भर्गो देवसंश्रुतिनाशनः अध्यात्मविद्यासारश्चाप्यध्यात्मकुशलः सुधीः अकल्मषः सत्यहेतुः सत्यदः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यः सत्यपराक्रमः अञ्जनाप्राणलिङ्गं च वायुवंशोद्भवः श्रुतिः भद्ररूपो रुद्ररूपः सुरूपश्चित्ररूपधृक् मैनाकवन्दितः सूक्ष्मदर्शनो विजयो जयः क्रान्तदिङ्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठः प्रसन्नात्मा ह्रस्वनासो वृकोदरः लम्बोष्ठः कुण्डली चित्रमाली योगविदाम्बरः पिपश्चित्कविरानन्दविग्रहो नल्पनाशनः फाल्गुनीसूनुरव्यग्रो योगात्मा योगतत्परः योगविद्योगकर्ता च योगयोनिर्दिगम्बरः अकारादिक्षकारान्तवर्णनिर्मितविग्रहः उलूखलमुखः सिद्धसंस्तुतः परमेश्वरः श्लिष्टजङ्घः श्लिष्टजानुः श्लिष्टपाणिशिखाधरः सुशर्मामितधर्मा च नारायणपरायणः जिष्णुर्भविष्णुरोचिष्णुर्ग्रसिष्णुस्थाणुरेव च हरिरुद्रानुकृद्वृक्षकम्पनो भूमिकम्पनः गुणप्रवाहः सूत्रात्मा वीतरागस्तुतिप्रियः नागकन्याभयध्वंसी कृतपूर्णः कपालभृत् अनुकूलोक्षयोपायो नपायो वेदपारगः अक्षरः पुरुषो लोकनाथस्त्र्यक्षः प्रभुदृढः अष्टाङ्गयोगफलभूः सत्यसन्धः पुरुष्टुतः श्मशानस्थाननिलयः प्रेतविद्रावणक्षमः पञ्चाक्षरपरः पञ्चमातृको रञ्जनोध्वजः योगिनी वृन्दवन्द्यश्रीशत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीन्द्रियवपुधृतदण्डो दशात्मकः अप्रपञ्चः सदाचारः शूरसेनो विदारकः बुद्धप्रमोद आनन्दः सप्तजिह्वपतिर्धरः नवद्वारपुराधारः प्रत्यग्रः सामगायनः षट्चक्रधामा स्वर्लोकभयहृन्मानदो मदः सर्ववश्यकरः शक्तिरनन्तोऽनन्तमङ्गलः अष्टमूर्तिधरो नेता विरूपः सर्वसुन्दरः धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दीप्रियस्वतन्त्रश्च मेखलीडमरुप्रियः लोहिताङ्गः समिद्वह्निश्षड्ऋतुश्चर्व ईश्वरः फलभुक्फलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मफलो धर्मो धर्मप्रदोर्धदः पञ्चविंशतितत्त्वज्ञस्तारको ब्रह्मतत्परः त्रिमार्गवसतिर्भीमः सर्वदुष्टनिबर्हणः ऊर्जस्वामी जलस्वामी शूली माली निशाकरः रक्ताम्बरधरो रक्तो रक्तमाल्याविभूषणः वनमाली शुभाङ्गश्च श्वेतश्वेताम्बरो युवा जयो जेयपरिवारः सहस्रवदनः कविः शाकिनी डाकिनी यक्षरक्षो भूतप्रभञ्जनः सद्यो जातः कामगतिर्ज्ञानमूर्तिर्यशस्करः शम्भुतेजः सार्वभौमो विष्णुभक्तः प्लवङ्गमः चतुर्नवतिमन्त्रज्ञः पौलस्य बलदर्पः सर्वलक्ष्मीप्रदः श्रीमानङ्गदप्रियवर्धनः स्मृतिबीजं सुरेशानः संसारभयनाशनः उत्तमः श्रीपरिवारः श्रीभुरुग्रश्च कामधुक् सदा गतिर्मातरिश्वा रामपादाब्जषट्पदः नीलप्रियो नीलवर्णो नीलवर्णप्रियः सुहृत् रामदूतो लोकबन्धुरन्तरात्मा मनोरमः श्रीरामध्यानकृदीश्वरः सदा किं पुरुषस्तुतः रामकार्यान्तरङ्गश्च शुद्धिर्गतिरनामयः पुण्यश्लोकः परानन्दः परेशप्रियसारथिः लोकस्वामी मुक्तिदाता सर्वकारणकारणः महाबलो महावीरः पारावारगतिर्गुरुः तारको भगवान् स्त्राता स्वस्तिदाता सुमङ्गलः समस्तलोकसाक्षी च समस्तसुरवन्दितः
सीता समेत श्रीरामपादसेवा दुरन्धरः इदं नाम सहस्रं तु योधीते प्रत्यहं नरः दुःखौघो नश्यते क्षिप्रं सम्पत्तिर्वर्धते चिरम् वश्यं चतुर्विधं तस्य भवत्येव न संशयः राजानो राजपुत्राश्च राजकीयाश्च मन्त्रिणः त्रिकालं पठनादस्य दृश्यन्ते च त्रिपक्षतः अश्वत्थमूले जपतां नास्ति वैरिकृतं भयम् त्रिकालपठनादस्य सिद्धिः स्यात् करसंस्थिता ब्राह्मे मुहूर्ते चोत्थाय प्रत्यहं यः पठेन्नरः ऐहिकामुष्मिकांसोऽपि लभते नात्र संशयः सङ्ग्रामे सन्निविष्टानां वैरिविद्रावणं भवेत् ज्वरापस्मारशमनं गुल्मादिव्याधिवारणं साम्राज्यसुखसम्पत्तिदायकं जपतां नृणां य इदं पठते नित्यं पाठयेद्वा समाहितः सर्वान् कामानवाप्नोति वायुपुत्रप्रसादतः इति श्रीहनुमत्सहस्रनामस्तोत्रम्।